ओम श्री गुरुभ्यो नमः। हरिः ओम। यदाग्नेयो भवति अग्निमुखाह्यर्धिः अथ यत्पौष्णः पुष्टिर्वै पूषा पुष्टिर्वैश्यस्य पुष्टिमेवावरुन्धे प्रसवाय सावित्रः अथ यत्त्वाष्ट्रः त्वष्टा हि रूपाणि विकरोति निर्वरुणत्वाय वारुणः अथो य एव कष्टसन् सूयते स हि वारुणः अथ यद्वैश्वदेवः वैश्वदेवो हि वैश्यः अथ यन्मारुतः मारुतो हि वैश्यः सप्तैतानि हवीगुंसि भवन्ति सप्तगणा वै मरुतः प्रश्निः पष्टौ हि मारुत्या लभ्यते विड्वै मरुतः विष एवैतन्मध्यतोऽभिषिच्यते तस्माद्वा एष विषः प्रियः विषो हि मध्यतोऽभिषिच्यते ऋषभचर्मेऽध्यभिषिञ्चति स हि प्रजनयिता दध्राभिषिञ्चति ऊर्ध्वा अन्नाद्यन्दधि ऊर्जैवैनमन्नाद्येन समर्धयति यदाग्नेयो भवति आग्नेयो वै ब्राह्मणः अथ यत्सौम्यः सौम्यो हि ब्राह्मणः प्रसवायैव सावित्रः अथ यद्बारहस्पत्यः एतद्वै ब्राह्मणस्य वाक्पतीयम् अथ यदग्निसोमीयः आग्नेयो वै ब्राह्मणः तौ यदा संगच्छेते। ॐ